जीवन्तु ममाङ्गानि वाक् प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्याम् मा ब्रह्म निराकरोद निराकरणमस्तु निराकरणं मेस्तु तदा आत्मनि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। ॐ शान्ति शान्ति शान्तिः। अस्माकं सर्वेभ्यो प्रियमित्रेभ्यः नमस्कारः। अस्माकम् अद्यतनप्रयासेन एकस्य दृष्टान्तस्य विषये वीडियो चित्रीकरणं करणीयमस्ति, यत् छान्दोग्योपनिषदः षष्ठाध्याये त्रयोदशेतमे खण्डे प्राप्यते। आगच्छन्तु तर्हि अविलम्बेन आरभामः, यत्र अहम् उद्धालक आरुणेः पक्षं गृह्णामि। अहं च श्वेतकेतुः इति आरुणेः पुत्रस्य पक्षं गृह्णामि। प्रणमामि पिताश्री। कथं तत्सत् जगतः मूलं, कथञ्च तत्सत् समग्र सृष्टिः उद्भूतः इति किम् एकेन दृष्टान्तेन मां विज्ञापयति वा? तथास्तु सौम्य, मम प्रियमाणाय भवते तद्विषये वदामि। प्रथमतः लवणं जलं च आनय। अस्तु, तथैव करोमि। किमर्थं लवणं जलं? जलं तु पिता पिपासा स्यात्, किमर्थं लवणं? न जाने, आनयामि। अत्र स्थापयामि। इदानीं जलेऽस्मिन् तत् लवणं स्थापय। अलम्। इदानीं वद, किं पूर्ववत् जलेऽस्मिन् तद् लवणं दत्त्वा पारयति वा भवान्? किञ्चित् कारणमपि न पश्यामि पिता। आम्, यतोहि लवणं विलीनमभूत्। यदि भवान् ऊर्ध्वतः जलं पिबति तस्य लवणस्य स्वादः भवति, यदि भवान् मध्यतः पिबति तथापि लवणस्वादः भवति, यदि भवान् अधस्तात् जलं पिबति तथापि लवणस्वादः एव भवति। लवणं सर्वेऽस्मिन् जले विलीनमभूत् इत्यस्मात् कारणात् तं पृथक् रूपेण द्रष्टुं न शक्यते। तथैव सौम्य, समग्रेऽस्मिन् जगति तद् व्याप्तं वर्तते। तत्तु साक्षात् इन्द्रियाणां सकाशात् अस्माभिः अवलोकयितुं न शक्यते तावदेव। तत् दैवीविशेषरूपेण सर्वेषु वस्तुषु सर्वावस्थासु विद्यमानं नित्यशाश्वततत्त्वमिति नान्यां नथितोऽर्थः। तदेव सत् अनूरणीयः इति महतो महीयः इति च समग्रजगतः आत्मनः अपि च मूलं भवति। तत् त्वमसि चेतचेतो त्वमसि।